नमो भगवते वासुदेवाय। अथ तृतीयोऽध्यायः। श्रीशुक उवाच। दृष्ट्वात्मनिजये व्यग्रान् नृपान् हसति भूरियम्। अहो मा विजिगीषन्ति मृत्योः क्रीडनका नृपाः। काम एष नरेन्द्राणां मोघः स्यात् विदुषामपि। येन फेनोपमे पिण्डे येति विस्रम्भिता नृपाः। पूर्वं निर्जित्य षट्वर्गं जेष्यामो राजमन्त्रिणः। ततः सचिव पौराप्त करीन्द्रानस्य कण्टिकान्। एवं क्रमेण जेष्यामः पृथिवीं सागरमेखलाम्। इत्याशाबद्ध हृदया न पश्यन्त्यन्तिकीर्तिकं। समुद्रावरणां जित्वा मां विशन्त्यब्धिमोजसा। कियदात्मजयस्यैतन् मुक्तिरात्मजये फलम्। यां विसृज्यैव मनवस्तत्सुताश्च कुरुद्वः। गता यथा गतं युद्धे तां मां जेष्यन्त्यबुद्धयः। मत्कृते पितृपुत्राणां भ्रातॄणां चापि विग्रहः। जायते ह्यसतां राज्ये ममताबद्धचेतसां। ममैवेयं महीकृत्स्ना न ते मूढेति वादिनः। वर्धमानमिथो घ्नन्ति म्रियन्ते मत्कृते नृपाः। पृथुः पुरुरवागाधे नहुषो भरतोऽर्जुनः। मान्धाता सगरो रामः खट्वाङ्गो धुन्धुहारगुः। रणबिन्दुर्ययातिश्च शर्याति शन्तनुर्गयः। भगीरथः कुवलया स्वः ककुत्स्थो नैषधो नृगः। हिरण्यकशिपुर्वृत्रो रावणो लोकरावणः। नमुचिः शम्बरो भौमो हिरण्याक्षोऽथ तारकः। अन्ये च बहवो दैत्या राजानो ये महेश्वराः। सर्वे सर्वविदः शूराः सर्वे सर्वजितो जिताः। ममतां मय्यवर्तन्त कृत्वोच्चैमर्त्यधर्मिणः। कथावशेषाः कालेन हि कृतार्थाः कृता विभो। कथा इमास्ते कथिता महीयसां विताय लोकेषु यशः परेयुषां। विज्ञानवैराग्यविवक्षया विभो वचो विभूति न तु पारमार्थ्यम्। यस्तुत्तमश्लोकगुणानुवादः सङ्गीयते भीक्ष्णममङ्गलघ्नः। तमेव नित्यं शृणुयादवीक्षणं कृष्णे मलां भक्तिमभीप्समानः। राजोवाच। केनोपायेन भगवन् कलेदोषान् कलौ जनाः। विधमिष्यन्त्युपचितांस् तन्मे ब्रूहि यथा मुने। युगानि युगधर्माश्च मानं प्रलयकल्पयोः। कालस्येश्वररूपस्य गतिं विष्णोर्महात्मनः। श्रीशुक उवाच। कृते प्रवर्तते धर्मश्चतुष्पात्तच्च नैधृतः। सत्यं दया तपोदान मितिपादा विभो नृप। सन्तुष्टाः करुणा मैत्राः शान्ता दान्ता स्थितिक्षवः। आत्मा रामाः समदृशः प्रायशः श्रमणा जनाः। त्रेतायां धर्मपादानां तुर्यांशो हीयते शनैः। अधर्मपादैरनृत हिंसा संतोष विग्रहैः। तदा क्रिया तपोनिष्ठा नाति हिंस्रा न लम्पटाः। त्रैवर्गिकाश्चै वृद्धा वर्णब्रह्मोत्तरा नृप। तपः सत्यदयादाने स्वर्धं ह्यसति द्वापरे। हिंसा तुष्ट्यनृतद्वेषैर्धर्मस्याधर्मलक्षणैः। यशस्विनो महाशालाः स्वाध्यायाध्ययने रताः। आढ्याः कुटुम्बिनो हृष्टा वर्णाः छत्रदुजोत्तराः। कलौ तु धर्महेतूनां तुर्यांशो धर्महेतुभिः। एधमानैः क्षीयमाणो ह्यन्ते सोऽपि विनङ्क्षति
तस्मिल्लुब्धा दुराचारा निर्दयाः शुष्कवैरिणः दुर्भगा भूरितरसाश्च शूद्रदासोत्तराः प्रजाः सत्त्वं रजस्तम इति दृश्यन्ते पुरुषे गुणाः कालसञ्चोदितास्ते वै परिवर्तन्त आत्मनि प्रभवन्ति यदा सत्त्वे मनोबुद्धीन्द्रियाणि च तदा कृतयुगं विद्या ज्ञाने तपसि यद्रुचिः यदा धर्मार्थिकामेषु भक्तिर्भवति देहिनां तदा त्रेता रजो वृत्ति जानीहि बुद्धिमन् यदा लोभस्त्वसन्तोषो मानोदम्भोऽथो मत्सरः कर्मिणां चापि काम्यानां द्वापरं तद्रजस्तमः यदा मायानृतं तन्द्रा निद्रा हिंसा विषादनं शोको मोहो भयं दैन्यं सकलिस्तामसः स्मृतः यस्मात् क्षुद्रदृशो मर्त्याः क्षुद्रभाग्या महाशनाः कामिनो वित्तहीनाश्च स्वैरिण्यश्च स्त्रियो सतीः दस्युत्कृष्टा जनपदा वेदाः पाखण्डदूषिताः राजानश्च प्रजाभक्षाः शिष्णोदरपरादुजाः अव्रता वटवो शौचा भिक्षवश्च कुटुम्बिनः तपस्विनो ग्रामवासा न्यासिनोत्यर्थलोलुपाः ह्रस्वकाया महाहारा भूर्यपत्यागतह्रियः शश्वत्कटुको भासिल्यश्चौर्यमायोरुसाहसाः परेष्यन्ति वै क्षुद्राः किराटाः कूटकारिणः अनापत्यपि मंस्यन्ते वार्तां साधु जुगुप्सितां पतिं त्यक्षन्ति निर्द्रव्यं भृत्या अप्यखिलोत्तमम् भृत्यं विपन्नं पतयः कौलं गाश्चापयस्विनीः पितृभ्रातृसृहज्ञातीं हित्वा सौहृदाः ननान्दृश्यालसंवादा दीनास्तैरा कलौ नराः शूद्राः प्रतिगृहीष्यन्ति तपोवेशोपजीविनः धर्मं वक्षन्त्यधर्मज्ञा अधिरोयोत्तमासनम् नित्यमुद्विग्नमनसो दुर्भिक्षकरकर्षिता निरन्ये भूतले राजन् ननावृष्टिभयातुराः वासोन्नपानशयनव्यवायस्नानभूषणैः हीनाः पिशाच सन्दर्शा भविष्यन्ति कलौ प्रजाः कलौ काकिडिकेऽप्यर्थे विग्रह्य त्यक्तसौहृदाः त्यक्षन्ति च प्रियान् प्राणान् हनिष्यन्ति स्वकानपि न रक्षिष्यन्ति मनुजाः स्थविरौ पितरावपि पुत्रान् सर्वार्थकुशलान् क्षुद्राः शिष्णोदरम्भराः कलौ न राजन् जगतां परं गुरुं त्रिलोकीनाथानतपादपङ्कजं प्रायेण मर्त्या भगवन्तमच्युतं यच्छन्ति पाखण्डविभिन्नचेतसः यन्नामधेयं म्रियमाणे आतुरः पतन् स्खलन् वा विविशो गृणन् पुमान् विमुक्तकर्मार्गल उत्तमां गतिं प्राप्नोति यच्छन्ति न तं कलौ जनाः पुंसां कलि कृतान् दोषान् द्रव्यदेशात्मसम्भवान् सर्वान् हरति चित्तस्थो भगवान् पुरुषोत्तमः श्रुतः सङ्कीर्तितो ध्यातः पूजितश्चाद्रतोऽपि वा नृणां धुनोति भगवान् हृतस्थो जन्मायुताशुभम् यथा हेम्ने स्थितो वह्निर्दुर्वडं हन्ति धातुजम् एवमात्मगतो विष्णुर्योगिनामशुभाशयम् विद्या तपः प्राणिनिरोधमैत्री तीर्थाभिषेकव्रतदानजप्यैः नात्यन्तशुद्धिं लभतेऽन्तरात्मा यथा हृदिस्थे भगवत्यनन्ते तस्मात् सर्वात्मना राजन् हृदयस्थं कुरु केशवं म्रियमाणो ह्यवहितस्ततो यासि परां गतिं म्रियमाणैरभिध्येयो भगवान् परमेश्वरः आत्मभावं नयत्यङ्ग सर्वात्मा सर्वसंशयः कलिर्दोषनिधे राजन् अस्ति एको महान् गुणः कीर्तनादेव कृष्णस्य मुक्तसङ्गः परं व्रजेत् कृते यध्यायतो विष्णुं
त्रेतायां यजतो मखैः द्वापरे परिचर्यायां कलौ तद्धरिकीर्तनात्। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे तृतीयोऽध्यायः। श्रीकृष्णार्पणमस्तु।